छात्राः विद्वांसश्च पुनः भवतां स्वागतम्। पूर्वम् अस्माभिः दृष्टं सायणाचार्यस्य वेदव्याख्यापद्धतिविषये। तस्मिन्नेव विषये इदानीं किञ्चित् अग्रे पश्यामः। कतिपय उदाहरणपूर्वकं किञ्चित् तदेव स्पष्टं ज्ञास्यामः। वेदार्थानुशीलनविषये अस्माभिः उक्तं पूर्वं यत् न पृथक्त्वेन मन्त्राः निर्वक्तव्याः, अयं अभ्यूढोऽपि श्रुतितोऽतितर्कतः इत्यादि निरुक्तवाक्यनिर्वचनपुरस्सरं निरुक्ते यदुक्तं यास्केन तत् अक्षरशः सर्वम् अस्माभिः सायणभाष्ये द्रष्टुं शक्यते इति। सायणः ऋग्वेदस्य प्रथमाष्टकभाष्ये व्याकरणप्रक्रिया ऋग्वेदशब्दानां प्रदर्शिता, तेनैव अस्य व्याकरणस्य अभिज्ञता ज्ञातुं शक्यते। तत्र स्वयमेव सायणेन उक्तं वर्तते, एतस्मिन् प्रथमोऽध्यायः श्रोतव्यः सम्प्रदायतः, व्युत्पन्नस्तावता सर्वं बोद्धुं शक्नोति बुद्धिमान् इति। संहितायाः भाष्ये तेन यथाक्रमं ब्राह्मणवाक्यानाम् उदाहरणपूर्वकं तत्तन्मन्त्राणाम् अर्थनिर्णयः विनियोगेन सह कृतः। अर्थनिर्णये ब्राह्मणानां महत्त्वं सायणात् पूर्ववर्ती भाष्यकारः श्रीमान् वेङ्कटमाधवः वदति इत्थम्। संहिताया स्तुरीयांशं विजानन्ति अधुनातनाः, निरुक्तव्याकरणयोरासीत् येषां परिश्रमः। अथ ये ब्राह्मणानां विवेक्तारः कृतश्रमाः, शब्दरीतिं विजानन्ति ते सर्वं कथयन्त्यपि इति अत्र इत्थं कथिते सति अनेनैव ज्ञायते यत् केवलं व्याकरणस्य निरुक्तस्य वाक्यानाम् उद्धरणपूर्वकम् अस्माभिः वेदस्य अर्थः अवगन्तुं शक्यते इति। किञ्च अत्र अस्माभिः ब्राह्मणवाक्यानाम् अपि आवश्यकता वर्तते। श्लोकयुगलेनानेन अस्माभिः स्पष्टं ज्ञातुं शक्यते यत् मन्त्राणाम् अर्थकरणं न केवलं निरुक्तव्याकरणयोः सहयोगेन भवितुमर्हति, किन्तु ब्राह्मणवाक्यानां विवेचनेनैव मन्त्रार्थाः सम्यक् स्फुटाः भवन्ति इति। सायणभाष्ये मन्त्रव्याख्यानावसरे सर्वदा तत्तन्मन्त्रब्राह्मणमपि सः उदाहरति सायणः। यथा तैत्तिरीयसंहितायाः दर्शपूर्णमासेष्टिमन्त्रव्याख्यानावसरे तद्ब्राह्मणगतस्य तृतीयाष्टकस्य द्वितीयतृतीयप्रश्नौ अपि सहैव उदाहृतः। तथैव सोमप्रकरणे तद्ब्राह्मणरूपं षष्ठकाण्डमपि सहैव व्याख्याति तैत्तिरीयशाखायाम्। अत्र अस्माभिः उदाहरणरूपेण तस्य अभिज्ञताविषये पश्यामः। मन्त्रोऽयं तैत्तिरीयसंहितायां वर्तते। नवो नवो भवति जायमानोऽह्ना अङ्केतृषसामेत्यग्रे भागं देवेभ्यो विदधात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः इति कश्चन मन्त्रः। अस्य मन्त्रभागस्य विनियोगः एतमादित्यं चरुं निर्वपेत् इति विधिवाक्येन विहिते आदित्यदेवताविषयकयागे विनियुक्तः वर्तते। अतः अस्य मन्त्रस्य विनियोगः आदित्यविषयकः वर्तते। अत एव आदित्यस्य चन्द्रदीप्तिकारणात् चन्द्राभेदेन आदित्यः इह स्तूयते इति वदति। प्रचन्द्रमा स्थिरति इत्यत्र चन्द्रमा इत्यस्य अर्थः आदित्यः इत्येव सायणेन कृतः। तदर्थम् आदित्यस्य चन्द्रदीप्तिकारणात् चन्द्राभेदेन इह स्तूयते इति उक्तम्। निरुक्तेऽपि तदेव उक्तं, तस्यैको रश्मिश्चन्द्रमसं प्रतिदीप्यते इति। पुनः श्रुतौ अपि उक्तं वर्तते, सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वः इत्यादि विविधवाक्योद्धरणपूर्वकं प्रयोगदृष्ट्या भाष्यम् अकरोत् सायणः। पुनः अन्यस्मिन् मन्त्रे अस्माभिः द्रष्टुं शक्यते, द्रप्सश्च स्कन्दपृथिवीमनुद्याम् इमञ्च योनिमुनियश्च पूर्वः तृतीयं योनिमनुसञ्चरन्तं द्रप्सञ्जुहों यनुसप्तहोत्राः इत्यस्मिन् मन्त्रे द्रप्सश्च स्कन्द इत्यत्र द्रप्सः मया हुतः हविर्भागः आदित्यस्थानेषु सञ्चरत् अस्मान् उपकरति तथा भावयामि इति अर्थः तेन कृतः। तच्च स्वकृतभाष्यवाक्यस्य समर्थनाय सः मनुस्मृतिमुदाहरति। अग्नौ प्रास्ताहुतिः सम्यगादित्यमुपतिष्ठते, आदित्याः जयते वृष्टिः, वृष्टेरन्नं ततः प्रजाः इति। इत्थं तत्र तत्र स्मृति निरुक्त व्याकरण ब्राह्मणादिवाक्यानाम् उद्धरणपूर्वकं सः सम्यक् व्याख्याति। अतः अत्र अस्माभिः द्रष्टुं शक्यते सर्वत्र सायणस्य परम्पराभिज्ञत्वम्। अपि च रुद्रप्रश्न इति विख्याते मन्त्रभागे तदीयं भाष्यं सरलं गम्भीरं च वर्तते। रुद्रप्रश्नस्य ज्ञानाङ्गत्वं विहाय यज्ञपद्धत्या एव
सायणः व्याख्यां कृतवान् इति केचन आधुनिकाः आक्षिपन्ति। ते च परम्पराज्ञानस्य अनभिज्ञाः इत्येव अस्माभिः वक्तव्यम्। सायणेन उक्तमेव रुद्रभाष्यस्य पूर्वपीठिकायाम् इष्टकाचतयः सर्वाश्चतुर्थैः समापिताः रुद्राध्याये पञ्चमे तु चित्यग्नौ होम उच्यते कर्मप्रकरणे पाठात् कर्माङ्गत्वमपि इष्यते इति सर्वम् उक्त्वा स्मृत्यागमपुराणेषु रुद्राध्यायप्रशंसनं बह्वस्ति तद्विस्तरेण रुद्रकल्पे विधास्यते इह कर्माङ्गता यादृक् वर्णिता ब्राह्मणेन तां बोद्धुं शब्दार्थमात्रस्य विवृतिः क्रियते मया इति स्पष्टमुक्तमेव। तत्सर्वम् अनभिज्ञाय इत्थं दोषारोपणं सम्यक् नास्ति। पुनः रुद्राध्यायस्य कश्चन मन्त्रः वर्तते, तत्र अस्माभिः द्रष्टव्यं स्तुहि श्रुतङ्गर्तसदंयुवानं मृगन्न भीममुपहत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्पन्निव पन्तु सेनाः इति मन्त्रः वर्तते। अत्र गर्तसदम् अर्थात् गर्तसदृशे हृदयपुण्डरीके सर्वदा तिष्ठन्तम् इति व्याख्या प्रदर्शयति। ततः भगवद्वचनमपि सः उद्धरति उपोद्बलकरूपेण। ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया इति भगवद्गीतावचनं समुद्धरति। पुनश्च तस्मिन्नेव प्रसङ्गे विकिरिदविलोहित इति कश्चन मन्त्रः वर्तते। विकिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्निव पन्तु ताः इति कश्चन मन्त्रः। तत्र विकिरिदविलोहित इत्यत्र सः कथयति स्वकीये भाष्ये विलोहितशब्दस्य द्वेधा अर्थः तेन कृतः। विलोहितः लौहित्यरहितः श्वेतः अर्थात् शिवः इति। अत एव सः वदति ध्येयो मुक्तापरागामृतरसकलिताद्रिप्रभः इति। पुनश्च काञ्चनाभोध्येयः पद्मासनस्थः इति च स्मृत्युक्तध्यानश्लोकस्य उद्धरणपूर्वकं विलोहितशब्दस्य पुनः स एव नारायणः इति अर्थात् विशेषेण लोहितः विष्णुः इति शिवः नारायणः इति च द्वेधा अर्थं सः प्रपञ्चयति आचार्यसायणः। इत्थं सर्वत्र उदाहर्तुं शक्यते। न केवलं सायणः तत्र तत्र स्मृतिवाक्यानाम् उद्धारणं करोति, अपि च तैत्रीयसंहितायाम् अपेक्षितस्थलेषु अथ मीमांसा इत्यादि आरभ्य जैमिनीयन्यायमाला विस्तरगतश्लोकान् उद्धृत्य मीमांसाविचारानपि प्रस्तौति। यथा एकजास्तुवत प्रजा अधीयन्त इत्यादि मन्त्रव्याख्यानप्रसङ्गे एकजास्तुवतेति सप्तदश सृष्टीः इत्यादि श्रुतिवाक्य उद्धरणपूर्वकं, पुनश्च सृष्टिरुपदधाति इति सृजति धातु युक्तमन्त्रैः उपधेयाः इष्टकाः सृष्टयः इत्यादि व्याख्यानसन्दर्भे अत्र मीमांसा इत्यारभ्य सायणः सृष्टिशब्दविषयकमीमांसाविचारः प्रदर्शितः वर्तते। बहुत्र अस्माभिः तैत्रीयसंहितायां द्रष्टुं शक्यते। सायणाचार्यस्य समग्रस्यापि वैदिकवाङ्मयस्य यदि अवलोकनं क्रियते चेत् तस्य गरिमा, वैदिकीपद्धतिः, परम्परागतविद्यासम्पत्तिः इत्यादि विषयाः अस्माभिः सम्यक् अवगन्तुं शक्यते। अद्यत्वे यदि सायणाचार्यस्य वेदभाष्यं यदि नाभविष्यत् तर्हि वेदार्थानुशीलनपरम्परायाः कीदृशी दयनीयदशा अभविष्यत् इति अस्माभिः ऊहितुमेव न शक्यते। तथा अस्य महत्त्वं वर्तते। अस्य महत्त्वविषये पाश्चात्याः अपि दत्तावधानाः आसन्। वेदार्थानुशीलने सायणाचार्यस्य अनुकम्पा एव पाश्चात्यानां महत् उपकारकम् आसीत् इति अस्माभिः निश्चप्रचं वक्तुं शक्यते। मुक्तकण्ठं तथ्यमिदं स्वीकरोति ऋग्वेदस्य आङ्ग्लानुवादकर्ता डाक्टर् विल्सन् महोदयः। सः स्वकीय ट्रान्स्लेशन् आफ् ऋग्वेद इति नामके ग्रन्थे वदति सायण undoubtedly had knowledge of his text far beyond the pretensions of any European scholar, and must have been in possession, either through his own learning or that of his assistants, of all the interpretations which have been perpetuated by traditional teaching from the early times. Iti kathayati. Undoubtedly had a knowledge of his text far beyond the pretensions of any European scholar. कश्चित् पाश्चात्यविद्वांसः तर्कितुमपि न शक्नोति ईदृशं ज्ञानं। तादृशी ज्ञानसम्पत्तिः सायणस्य आचार्यस्य आसीत् इति सः स्वयं स्वीकरोति। पुनश्च सायणभाष्यस्य प्रथम यूरोपियन् सम्पादकाः मैक्स् मुलर् महाभागाः सोऽपि कथयति, नितान्तं सत्यम् एव कथयति, we ought to bear in mind that 5 and 25 years ago we could not have made even our first steps.
we could never at least have gained a firm footing without his leading strings इति सः मुक्तकण्ठं स्वीकरोति स्वकीये इंट्रोडक्शन टू ऋग्वेद नामके ग्रन्थे। एकस्यैव मन्त्रस्य विनियोगानुसारं भिन्नभिन्नरूपेण वर्णनं सर्वासामपि ऋचाम् आधियज्ञपूर्वकमेव व्याख्यानं कृतम् इत्यादि आक्षेपाः सायणस्य उपरि आधुनिकैः अधुना क्रियन्ते। आक्षेपाः इमे न युक्तियुक्ताः न तर्कसङ्गताः इत्यपि अस्माभिः अवधेयम्। सायणाचार्यस्य वेदार्थे महत्पाटवमासीत् इति तु सत्यमेव, परं सत्यमिदं। ज्ञानोपास्तदृष्ट्यापि तेन बहुषु स्थलेषु व्याख्या अकरोत्। तच्च तादृशी व्याख्या यदि द्रष्टव्या इत्युक्ते वाक् सृष्टि पुरुष हिरण्यगर्भादि सूक्तस्य भाष्यं द्रष्टुं शक्नुवन्ति। तत्र सायणाचार्येण ज्ञानपरकमपि व्याख्यानं कृतं वर्तते। अन्ततो गत्वा अस्माभिः निष्ठप्रचरूपेण इदं निर्विवादमिदं वक्तुं शक्यते यत् वेदार्थनामकदुर्गमदुर्गे अस्माभिः प्रवेशः प्राप्तव्यः इत्युक्ते सायणाचार्यस्य वेदार्थप्रकाशनामक वेदभाष्य रूपसिंहद्वारेणैव शक्यते इति कथनं नितरां साधुरेव इति अस्माभिः वक्तुं शक्यते। इत्थम् अस्माभिः सायणाचार्यस्य विषये यथामति यथाशक्यं यथायोग्यं किञ्चित् अवलोकितम्। धन्यवादः।